श्रीगुरुभ्यो नमः। शिवाय गुरवे नमः। श्रीमात्रे नमः। चतुष्षष्ट्या तन्त्रैः सकलमधिसन्धाय भुवनं स्थितस्तत्तसिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धान् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतदरिदम् शिवशक्तिः कामः क्षितिरधरविश्रितकिरणः स्मरोऽहं सः चक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः त्रिषुभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिर्मिहिरवक्षोरुहयुगौ तवात्मानं मन्ये भगवति नवात्मानमनघौ अतः शेषशेषित्ययमुभयसाधारणतया स्थितसम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमानत्वं भूमि त्वयि परिणतायां नहि परौ त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभ्रुषे तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरौ परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकौ शिवं सेवे देवीमपि शिवसमानाव्यवसितां ययोकान्त्या यान्त्या शशिकिरणसारूप्य शरणे विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्नीलत्संवित्कमलमकरन्दैकरसिकौ भजेऽहं सद्वन्द्वं किमपि महतां मानसचरौ यदालापादष्टा दशगुणितविद्या परिणतिः यदा दत्ते दोषात् गुणमखिलमद्भ्यः पयैव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतौ तमीडे संवर्तौ जननि महतीं तां च समयां यदा लोके लोकान् दहति महती क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वस्त्वं शक्त्या तिमिरपरिपन्थिस्फुरणय स्फुरन्नानारत्नाभरणपरिणतेन्द्रधनुषौ तव श्यामौ मेघौ कमपि मणिपूरैकशोभितौ
शरणौ निषेवे वर्षं तं हरमिहिरतप्तं त्रिभुवनौ।